साईबाबा अष्टोऽत्र नामावली ॐ श्री साईनादाय नमः ॐ श्रीलक्ष्मीनारायणाय नमः ॐ श्रीकृष्णरामशिवमारुत्यादिरूपाय नमः ॐ शेषसायिने नमः ॐ वरीतडश्रीरडिवासिने नमः ॐ भक्तहृदालयाय नमः ॐ सर्वहृद्वासिने नमः ॐ भूदावासाय नमः ॐ भूतभविष्यद्भाववर्जिताय नमः ॐ कालादिदाय नमः ॐ कालाय नमः ॐ कालकालाय नमः ॐ कालदर्पधर्मणाय नमः ॐ मृजिन्याय नमः ॐ अमर्त्याय नमः ॐ मर्द्याय भयप्रदाय नमः ॐ जीवादाराय नमः ॐ सर्वादाराय नमः ॐ भक्तावनसमर्थाय नमः ॐ भक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रधाय नमः ॐ ग्यक्षेमधाय नमः ॐ धनमाङ्गल्यप्रधाय नमः ॐ बुद्धिसिद्धिदाय नमः ॐ पुत्रमित्रकळत्रबन्धुधाय नमः ॐ योगक्षेमवहाय नमः ॐ न्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिसर्वकाभवर्गन्धदाय नमः ॐ नमः ॐ भुक्तिमुक्तिसवर्काभवर्गदाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यामिने नमः ॐ सच्चिदात्मने नमः ॐ आनन्दाय नमः ॐ आनन्ददाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ओम् परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगदत्पित्रे नमः ॐ भक्तानां मातृभातृपितामहाय नमः ॐ भयप्रदाय नमः ॐ भक्तफलाधिनाय नमः ॐ भक्तानुग्रहकदाय नमः ॐ शरणागरवत्सनाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यदाय नमः ॐ प्रेमप्रदाय नमः ॐ संशयहृदयदौर्बल्यपापकर्मवासनाशयकराय नमः ॐ हृदयग्रन्थिभेदकाय नमः ॐ कर्मध्वंसिने नमः ॐ सुप्तसप्तसिद्धिदाय नमः ॐ गुणातीतगुणात्मने नमः ॐ अनन्दकल्याणगुणाय नमः ॐ अमिदपराक्रमाय नमः ॐ जयिने नमः ॐ दुर्दर्शाचोभ्याय नमः ॐ जिदाय नमः ॐ त्रिलोकेषु अस्कन्धिरगदाय नमः ॐ असख्यरचिताय नमः ॐ सर्वशक्तिमूर्तये नमः ॐ स्वरूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूपव्यय नमः ॐ नमः ॐ सूक्ष्मायाय नमः ॐ सर्वान्तर्यामिने नमः ॐ मनोवागधीनाय नमः ॐ प्रेममूर्तये नमः ॐ नमः ॐ असहाय सहायाय नमः ॐ नादनादधीनबन्धवे नमः ॐ सर्वपारापृथे नमः ॐ अघर्माणे कर्मसुकर्मणे नमः ॐ पुण्यश्रवणकीर्तनायाय नमः ॐ तीर्णाय नमः ॐ वासुदेवाय नमः ॐ सदां सदाये नमः ॐ सत्परायणाय नमः ॐ लोकनाय नमः ॐ भावनानकाय नमः ॐ अमृतांसवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्यतप्यादिसुश्रुदाय नमः ॐ सत्यधर्मपारायणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिसङ्कल्य नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ सद्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सत्यतत्त्वबोधकाय नमः ॐ मादिसर्व अज्ञानध्वंसिने नमः ॐ अवेदानन्दानुभवप्रदाय नमः ॐ समसर्वमदसम्मदाय नमः ॐ दक्षिणामूर्तिये नमः ॐ वेङ्कटेशरमणाय नमः ॐ अद्भुदानन्दचर्याय नमः ॐ प्रबन्नार्तिसहाराय नमः ॐ संसार नमः ॐ सर्वविद्वत्सर्वदोमुखाय सर्व नमः ॐ सर्वान्तर्वाहिदत्थिदाय नमः ॐ सर्वमङ्गलहराय नमः ॐ सर्वाभीष्टप्रधाय नमः ॐ समरससन्मार्गस्थापनाय नमः ॐ श्रीसमर्थसद्गुरु साईनादाय नमः